सर्वेभ्यः। अधुना वयं शिक्षामनोविज्ञानस्य उद्देश्यानि कानि इति पश्यामः। सर्वप्रथमम् उद्देश्यं नाम किम् इति जानीमः। उद्देश्यं नाम किम् इति जानीमः। पश्यामः, किमपि कार्यम् अस्माभिः क्रियते चेत् सर्वप्रथमं प्रयोजनं किं भवितुम् अर्हति इति चिन्तयामः। उच्यते अस्माकं शास्त्रेषु प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। यदि प्रयोजनं किमपि नास्ति तर्हि मूर्खः अपि किमपि तत्र कर्तुम् अग्रे न गच्छति इत्यभिप्रायः। एवं सामान्यभाषया यदि वयं चिन्तयामः, उद्देश्यं नाम किं भवति? अस्माकं सामान्यभाषायां प्रयोजनम् इति अर्थः सिद्ध्यति। अर्थात् उद्देश्यं नाम अस्माभिः स्वीकर्तुं शक्यते प्रयोजनम् इति। एवं शिक्षामनोविज्ञानस्य उद्देश्यानि, अर्थात् शिक्षामनोविज्ञानस्य अध्ययनेन कानि प्रयोजनानि सिद्ध्यन्ति इति अभिप्रायः। शिक्षामनोविज्ञानस्य अध्ययनेन कानि उद्देश्यानि अर्थात् प्रयोजनानि सिद्ध्यन्ति इत्यभिप्रायः। एवम् अद्य वयं तस्य शिक्षामनोविज्ञान पठनस्य अथवा अध्ययनस्य उद्देश्यानि पश्यामः। सर्वप्रथमम् ऑब्जेक्टिव्स ऑफ द सेशन, प्रकृतकक्ष्यायाः, अर्थात् अस्य चलचित्रस्य दर्शनेन किं प्रयोजनं भवितुमर्हति। अस्य चलचित्रस्य दर्शनेन प्रयोजनं किं भवति इति पश्यामः। प्रकृतकक्ष्यायाः उद्देश्यानि इति नाम्ना। आफ्टर completion of the class, the students will be able to explain the objectives of educational psychology. एतस्य चलच्चित्रस्य दर्शनात् परम् अथवा एतस्याः कक्ष्यायाः अनन्तरं भवन्तः सर्वेपि शिक्षामनोविज्ञानस्य उद्देश्यानि, ऑब्जेक्टिव्स कानि भवितुम् अर्हन्ति इति स्वयं वक्तुं शक्नुवन्ति। एतस्य अध्ययनस्य फलितम् अथवा प्रयोजनम् एतत् भवति यत् कक्ष्यायाः समाप्तेः अनन्तरं भवन्तः एजुकेशन् सैकालजि, शिक्षामनोविज्ञानस्य उद्देश्यानि अथवा प्रयोजनं किं भवितुमर्हति इति भवन्तः वक्तुं शक्नुवन्ति। एतद् अद्यतनकक्ष्यायाः मम स्वीकृतम् उद्देश्यं भवति। आगच्छन्तु पश्यामः शिक्षामनोविज्ञानस्य उद्देश्यानि कानि भवितुमर्हन्ति। तत्र प्रथमं वयं शिक्षायाः उद्देश्यं पश्यामः। आदौ वयं किं पश्यामः? शिक्षायाः उद्देश्यं। शिक्षामनोविज्ञानस्य उद्देश्यज्ञानात् पूर्वं वयं शिक्षायाः उद्देश्यं किमिति पश्यामः। व्यक्तेः अन्तर्निहितशक्तीनां सहजरूपेण स्वाभाविकरूपेण विकासं प्रापयित्वा स्वाभाविकरूपेण विकासं प्रापयित्वा तद्व्यक्तेः सर्वाङ्गीणविकासं च सम्पाद्य तां व्यक्तिं समाजोपयोगी नागरिक इव निर्माणम् एव शिक्षायाः उद्देश्यम्। किमर्थम् अस्माभिः शिक्षा दीयते, अर्थात् किमर्थम् अस्माभिः पाठ्यते इत्यस्य अभिप्रायः नागरिकनिर्माणम्। कीदृशस्य नागरिकस्य निर्माणं? समाजोपयोगिनः नागरिकस्य निर्माणम्। एतद् भवति शिक्षायाः उद्देश्यं। किं सः छात्रः स्वयं समाजोपयोगी नागरिकः भवितुमर्हति वा? नास्ति। तत्र व्यक्तौ
कानिचन परिवर्तनानि अपेक्षितानि। कानि तानि? तस्य छात्रस्य अन्तर्निहितशक्तीनां काश्चन शक्तयः भवन्ति छात्रेषु, तासां शक्तीनां सहजरूपेण स्वाभाविकरूपेण विकासः सम्पाद्यः। अन्तर्निहितशक्तीनां सहजरूपेण विकासः अस्माभिः प्राप्तव्यः। अनन्तरं सर्वाङ्गीनविकासः च सम्पादनीयः। सर्वाङ्गीनविकासः आल्रौण्ड् इत्यस्य अभिप्रायः शारीरिकविकासः एवं मानसिकविकासः एवं सामाजिकविकासः, सांवेगिकविकासः, एवम् अस्माभिः वक्तुं शक्यते आध्यात्मिकविकासः, नैतिकविकासः इत्यादयः अपि। एवम् एतेषु सर्वेषु शारीरिक मानसिक इत्यादि पक्षेषु यदि विकासः अस्ति तर्हि एव सर्वाङ्गीनविकासः अस्ति इति अस्माभिः वक्तुं शक्यते। नो चेत् अस्माभिः वक्तुं न शक्यते इत्यभिप्रायः। एवम् अस्माभिः किं करणीयम्? अन्तर्निहितशक्तीनां विकासः सम्पादनीयः। अनन्तरं सर्वाङ्गीनविकासः अपि सम्पाद्यः। कस्य? छात्रस्य। एतद्द्वयं यदि भवितुम् अर्हति तदा सः छात्रः समाजोपयोगी नागरिकः इव भवितुम् अर्हति। तादृशस्य समाजोपयोगिनः नागरिकस्य निर्माणम् एव शिक्षायाः उद्देश्यम् इत्यर्थः। एवम् एतद् भवति शिक्षायाः उद्देश्यम्। इदानीं शिक्षा मनोविज्ञानस्य उद्देश्यं किं भवितुमर्हति इति पश्यामः। इतः पूर्वं प्रदर्शितं शिक्षायाः उद्देश्यं यदस्ति तद् मनसि स्थापयन्तु, अग्रे पश्यन्तु। इदानीम् अत्र किं लिखितं? शिक्षा उद्देश्यानां प्राप्तौ सहायता प्रदानम्। एतद् भवति शिक्षा मनोविज्ञानस्य प्रमुखम् उद्देश्यं। किमस्ति? शिक्षा उद्देश्यानां प्राप्तौ सहायता प्रदानम्। तर्हि शिक्षायाः उद्देश्यं किम्? इतः पूर्वम् अस्माभिः ज्ञातमस्ति समाजोपयोगी नागरिकः इव छात्रस्य निर्माणं। तत् शिक्षायाः उद्देश्यं। तस्य शिक्षोद्देश्यस्य प्राप्तौ सहायतां किं करोति? शिक्षा मनोविज्ञानं करोति। शिक्षा उद्देश्यस्य प्राप्तये शिक्षा मनोविज्ञानं साहाय्यम् आचरति इति अभिप्रायः। एवं शिक्षा मनोविज्ञानस्य प्रमुखम् उद्देश्यं शिक्षायाः उद्देश्यानां प्राप्तौ सहायता प्रदानम्। सामान्यभाषायां वदामः चेत् शिक्षायाः यान्यपि उद्देश्यानि भवन्ति, शिक्षायाः यानि उद्देश्यानि भवन्ति तानि सर्वाणि अपि शिक्षा मनोविज्ञानस्यापि उद्देश्यानि। यतोहि शिक्षायाः उद्देश्यानां प्राप्तौ सहायता प्रदानम् एव शिक्षा मनोविज्ञानस्य उद्देश्यम्। अस्तु, अग्रे गच्छामः। इदानीं शिक्षायाः उद्देश्यं तु अस्माभिः ज्ञातमेव। व्यक्तेः अन्तर्निहितशक्तीनाम् इत्यादि इतः पूर्वमेव अस्माभिः ज्ञातमेव। तर्हि किं कुर्मः? अत्र विषयद्वयं वर्तते। कुत्र? एतस्मिन् उद्देश्ये विषयद्वयं वर्तते। एतदेव शिक्षोद्देश्यं शिक्षा मनोविज्ञानस्यापि मुख्यम् उद्देश्यं भवति इति अस्माभिः इतः पूर्वमेव ज्ञातं। तर्हि एतत् उद्देश्यं कथं द्विधा भवति इति पश्यामः। शिक्षा मनोविज्ञानस्य मुख्योद्देश्यं किं? मुख्योद्देश्यं शिक्षायाः यदुद्देश्यमस्ति तदेव
एतदेव शिक्षामनोविज्ञानस्यापि मुख्योद्देश्यम्। एतत् मुख्योद्देश्यं द्विधा, एतद् शिक्षामनोविज्ञानस्य मुख्योद्देश्यं द्विधा विभज्यते। द्विधा कथं? छात्रव्यवहारे अधिकाधिकं परिवर्तनस्य परिमार्जनस्य च सम्पादनं। भवन्तः छात्रं समाजोपयोगी नागरिक इव निर्माणं कर्तुमिच्छन्ति, तस्य अन्तर्निहितशक्तीनां विकासं प्रापयितुमिच्छन्ति, एवं सर्वाङ्गीनविकासं च प्राप्तुमिच्छन्ति। एतत् सर्वं किम्? अधिकाधिकं तस्मिन् छात्रे परिवर्तनसम्पादनम्। यदि परिवर्तनं भवति तदानीमेव किल सः किं कर्तुं शक्नोति? सर्वाङ्गीनविकासं प्राप्तुं शक्नोति, एवं समाजोपयोगी नागरिकः भवितुमर्हति, अन्तर्निहितशक्तीनां विकासमपि सः प्राप्नोति। यदि परिवर्तनं किमपि नास्ति तर्हि तत्र कोऽपि विकासः भवितुं नार्हति। एवं तस्य मुख्योद्देश्यस्य विभागः द्विधा कर्तुं शक्यते। एकं छात्रव्यवहारे अधिकाधिकपरिवर्तनसम्पादनम्। एतद्भवति छात्रेण सम्बद्धम्। इदानीं द्वितीयं पश्यामः। अध्यापकानाम् अर्थात् भवतां स्वशिक्षणे अपेक्षितसंशोधनसम्पादने सहयोगप्रदानम्। भवन्तः अध्यापकरूपेण कक्षायां गच्छन्ति, तदानीं भवतां शिक्षणे कदाचित् न्यूनता अनुभूयते, अथवा भवन्तः नवीनताम् आनेतुमिच्छन्ति, नूतनताम् आनेतुमिच्छन्ति। तदानीं किं करणीयं? संशोधनं करणीयं। यदि न्यूनता अस्ति, दोषः अस्ति, तर्हि संशोधनम् अपेक्षितं। यदि भवन्तः नूतनताम् आनेतुमिच्छन्ति, तदानीमपि संशोधनम् एव अस्माभिः करणीयं। तर्हि एतत् संशोधनसम्पादने कः साहाय्यं करोति? शिक्षामनोविज्ञानं साहाय्यं करोति, साहाय्यमाचरति। यदि छात्राः किमपि नावगच्छन्ति तर्हि वयं किं कुर्मः? अध्यापकाः अस्माकं शिक्षणे किञ्चित् परिवर्तनम् आनयामः। तद्वत् अध्यापकानां स्वशिक्षणे अपेक्षितसंशोधनसम्पादनाय शिक्षामनोविज्ञानं किं करोति? साहाय्यम् आचरति। एवम् एतत् शिक्षायाः उद्देश्यं यदपि अस्ति तत् आदौ शिक्षामनोविज्ञानस्यापि मुख्योद्देश्यं भवति। तत् मुख्योद्देश्यं द्विधा अत्र प्रदर्शितवत् द्विधा विभज्यते। एकं छात्रसम्बद्धं भवति, अपरम् अध्यापकशिक्षणसम्बद्धं भवति इति फलितार्थः। एवं तस्मिन् मुख्योद्देश्ये भागद्वयम्। एकः भागः छात्रेण सम्बद्धः, अपरः भागः अध्यापकशिक्षणेन सम्बद्धः इत्यर्थः। एवं एतदेव उद्देश्यद्वयं किं भोः? इदानीम् एकं भवति छात्रसम्बद्धम् उद्देश्यं, द्वितीयं भवति अध्यापकशिक्षणसम्बद्धम् उद्देश्यम्। एतदेव उद्देश्यद्वयं नाम्ना एतयोः द्वयोः स्वीकृतिः भवति। एवम् एतदेव उद्देश्यद्वयम् आधारीकृत्य शिक्षामनोविज्ञानस्य अन्यानि उद्देश्यानि स्वीकृतानि। अन्यानि बहूनि शिक्षामनोविज्ञानस्य उद्देश्यानि सन्ति। तेषां सर्वेषाम् उद्देश्यानाम् आधारः कः? एकं भवति छात्रसम्बद्धम् उद्देश्यम्, अपरं भवति अध्यापकशिक्षणसम्बद्धम् उद्देश्यम्। सर्वप्रथमम् अस्माभिः प्रथम उद्देश्यम् अर्थात् छात्रसम्बद्धम् उद्देश्यम् अस्माभिः सम्प्रति दृश्यते। अर्थात् शिक्षामनोविज्ञानस्य
उद्देश्यानि मया प्रस्तूयन्ते तत्रापि छात्रेण सम्बद्धानि वयम् आदौ पश्यामः। तत्र प्रथमम् उद्देश्यं भवति छात्राणां योग्यतायाः, क्षमतायाः, सामर्थ्यस्य ज्ञानप्राप्तिः। कः करोति ज्ञानप्राप्तिम्? अध्यापकः करोति। छात्राणां योग्यतायाः, क्षमतायाः, सामर्थ्यस्य ज्ञानप्राप्तिः। पुनः छात्राणां रुचेः ज्ञानप्राप्तिः। कस्य छात्रस्य कस्मिन् वस्तुनि रुचिः अस्ति इति ज्ञानप्राप्तिः इति द्वितीयम् उद्देश्यं शिक्षामनोविज्ञानपठनस्य। तृतीयं छात्राणां विकासात्मकविशेषताणां ज्ञानप्राप्तिः। कस्मिन् वयसि कथं छात्राणां शारीरिकविकासः, मानसिकविकासः, साङ्वेगिकविकासः इत्यादयः भवन्ति, कस्मिन् वयसि कीदृशः विकासः भवितुमर्हति इति ज्ञानप्राप्तिः तृतीयम् उद्देश्यं। चतुर्थं छात्राणां वंशानुक्रमस्य ज्ञानप्राप्तिः। वंशानुक्रमः हेरिडिटी अथवा वंशानुक्रमः इत्यस्य अभिप्रायः मातुः एवं पितुः। सुलभतया वदामि चेत् पित्रोः, मातापित्रोः वयं सर्वेपि कानिचन लक्षणानि प्राप्नुमः, केचन गुणाः प्राप्यन्ते, अस्माभिः प्राप्यन्ते मातापित्रोः अथवा मातामही, मातामहः, पितामही, पितामहः, एवं प्रपितामहः, प्रपितामही, प्रमातामहः, प्रमातामही, ततः पूर्वजाः अपि। एतेभ्यः प्रायः 7 वंशानुक्रमपर्यन्तम् अस्माभिः किं प्राप्यते? लक्षणानि प्राप्यन्ते। तेषां पूर्वजानां लक्षणानि प्राप्यन्ते। कथं? जैगोट् माध्यमेन। अग्रे अहं वदामि जैगोट् नाम किम् इति। जैगोट् नाम किमपि नास्ति, मातुः शुक्राणुना संयुक्तः पितुः वीर्यकणम् एव जैगोट्। तर्हि जैगोट् रूपेण अस्माभिः वंशानुक्रमः प्राप्यते, नाम पूर्वजानां लक्षणानि, गुणाः इत्यादयः अस्माभिः प्राप्यते। तर्हि तस्य वंशानुक्रमस्य ज्ञानप्राप्तिः अपरम् उद्देश्यम्। पुनः छात्राणां वातावरणस्य परितः स्थितं, छात्राणां परितः आवृतम् अथवा स्थितं वातावरणं यदपि अस्ति तस्य ज्ञानप्राप्तिः अपरम् उद्देश्यम्। छात्राणां विकासस्य विभिन्न अवस्थानां, विभिन्नपक्षाणां च अध्ययनं। छात्राणां विकासे विभिन्न अवस्थाः भवन्ति, एवं विभिन्नपक्षाः भवन्ति। विभिन्न अवस्थाः नाम शैशवावस्था, एवं बाल्यावस्था, किशोरावस्था, एवं अवस्थाः भवन्ति। विभिन्नपक्षाः नाम शारीरिकविकासपक्षः, मानसिकविकासपक्षः, साङ्वेगिकविकासपक्षः। एवं विकासः कथं भवति? सम्यक् मनसि स्थापयन्तु। विकासः अवस्थासु भवति, पुनः पक्षेषु भवति। शैशवावस्थायां विकासः भवति, एवं बाल्यावस्थायां विकासः भवति। तद्वत् शैशवावस्थायां शारीरिकपक्षे विकासः भवति, बाल्यावस्थायामपि शारीरिकपक्षे, एवं मानसिकपक्षे। एवं विकासः विभिन्न अवस्थासु, विभिन्नपक्षेषु च भवति। तर्हि तासाम् अवस्थानां, तेषां पक्षाणां च अध्ययनम् अपरम् उद्देश्यम्। एवं अपरम् उद्देश्यं वयं पश्यामः, छात्राणां वैयक्तिकभिन्नताः, पुनः विशिष्टव्यवहारस्य च अध्ययनं। सर्वेपि बालाः, छात्राः भिन्नभिन्नाः, सर्वेपि छात्राः भिन्नभिन्नाः भवन्ति। तर्हि तस्यैव नाम अस्ति वैयक्तिकभिन्नता। वैयक्तिकभिन्नता नाम एक दूसरे से समान नहीं है। तर्हि तस्य इंडिविजुअल डिफरेंसेस,
वैयक्तिकभिन्नतानाम् अध्ययनम् एवं विशिष्टव्यवहारस्य। कदाचित् छात्रः विशिष्टं किमपि व्यवहारं प्रदर्शयति, तस्य विशिष्टं भवति। यथा तारे ज़मीन् पर ईशान पायी इति बालकस्य व्यवहारं किञ्चित् विशिष्टं व्यवहारं, तर्हि तादृशस्य विशिष्टव्यवहारस्य अध्ययनम् अपि शिक्षामनोविज्ञानस्य उद्देश्यं भवितुम् अर्हति। एवम् एते अत्र 7 अंशाः मया प्रदर्शिताः। एतानि शिक्षामनोविज्ञानस्य उद्देश्यानि भवन्ति। यदि वयं पश्यामः, छात्रसम्बद्धानि एतानि उद्देश्यानि भवितुम् अर्हन्ति। सम्प्रति वयम् अध्यापकेन सम्बद्धानि उद्देश्यानि पश्यामः, विशिष्य अध्यापकशिक्षणेन सम्बद्धानि उद्देश्यानि पश्यामः। एषः द्वितीयः अंशः उद्देश्येषु। अधिगमप्रक्रियायाः ज्ञानप्राप्तिः अध्ययनं च इति प्रथमम् उद्देश्यं भवति अध्यापकसम्बद्धेषु उद्देश्येषु। अधिगमप्रक्रिया नाम कथं बालकेषु, छात्रेषु, बालिकासु, छात्रासु च अधिगमः भवति, कैसे लोग जानते हैं, तर्हि तस्याः अधिगमप्रक्रियायाः ज्ञानप्राप्तिः, विकास करना। पुनः अधिगमप्रक्रियायाः अध्ययनं, कथम् अध्ययनप्रक्रिया भवितुमर्हति इति ज्ञात्वा तस्य उपरि अध्ययनम्, एतत् 8मम् उद्देश्यम् अथवा अध्यापकसम्बद्धेषु प्रथमम् उद्देश्यं। पुनः द्वितीयं शिक्षणसिद्धान्तानां, शिक्षणविधीनाम् अध्ययनं। शिक्षणसिद्धान्ताः केचन भवन्ति, भवन्तः संस्कृतशिक्षणे अवगच्छन्ति। एकम् अहं वदामि ज्ञापनार्थं, सरलात् कठिनं प्रति इति एकः विषयः, सरलात् कठिनं प्रति। आप कुछ पढ़ा रहे हैं तो कैसे पढ़ाते हैं? पहले कठिन चीज़ पढ़ाते हैं, बाद में सरल चीज़ पढ़ाते हैं, ऐसे नहीं। सबसे पहले सरल विषय जो है वो विषय को पढ़ाना चाहिए। सरल से लेकर कठिनता के ओर हमको पढ़ाना चाहिए। पहले आप कठिन पढ़ाएंगे, बच्चे कुछ भी समझ नहीं पाते हैं, और क्या होगा, आपकी मेहनत पूरा व्यर्थ हो जाएगा। इसीलिए सरलात् कठिनं प्रति इति एकं शिक्षणसूत्रं भवति। एवं तादृशानां शिक्षणसिद्धान्तानां शिक्षणविधिः नाम विधिः मेथड्। अग्रे भवन्तः संस्कृतशिक्षणे जानन्ति, दण्डान्वयविधिः अथवा खण्डान्वयविधिः इति अन्वयविधिः अस्ति। दण्डान्वयः एवं खण्डान्वयः। केचन विधयः तत्र अध्यापकेन प्रस्तूयन्ते। तेषां विधीनाम् अध्ययनं, शिक्षणसिद्धान्तानाम् अध्ययनं भवति, एवं शिक्षणविधीनां च अध्ययनं शिक्षामनोविज्ञानस्य अपरम् उद्देश्यम्। शिक्षणसामग्रेः अधिगमसामग्रेश्च निर्माणं। शिक्षणसामग्री यथा आप पढ़ाने के लिए क्या करते हैं, एक चार्ट बनाते हैं, चार्ट में कुछ चित्रांकन करके ले जाते हैं, नहीं तो एक मॉडल बनाते हैं, प्रतिकृति बोलते हैं। जैसे भगवान जगन्नाथ जी की मूर्ति की प्रतिकृति हम बनाते हैं, तो वो शिक्षण सामग्री में होता है। और अधिगम सामग्री, अभी मैं एक वीडियो बना रहा हूँ। ये वीडियो किस लिए बना रहा हूँ, आपके अधिगम हो करके बना रहा हूँ। तो ये क्या होगा, अधिगम सामग्री होगा। ये क्या होगा, अधिगम सामग्री। एवं शिक्षण सामग्रेः अधिगम सामग्रेश्च निर्माणम् इति अपरम् उद्देश्यम्। एवं शैक्षिकसमस्यानाम् अध्ययनं। कक्षागतपरिस्थितिषु काः समस्याः भवन्ति इति अध्ययनं।
इत्यपि अपरम् उद्देश्यम्। एवं अद्य अस्माभिः शिक्षामनोविज्ञानस्य उद्देश्यानि इति विषयः अत्र पठितः। सर्वप्रथमम् अस्माभिः ज्ञातं शिक्षायाः उद्देश्यम् एव। शिक्षायाः उद्देश्यं किम् आसीत्? छात्रस्य अन्तर्निहितशक्तीनां विकासः, सर्वाङ्गीनविकासः इति द्वयं सम्पाद्य किं करणीयं? तस्य छात्रस्य समाज उपयोगी नागरिक इव निर्माणम् इति शिक्षायाः उद्देश्यम् अस्माभिः दृष्टम्। एवम् एतस्य उद्देश्यस्य प्राप्तिः एव शिक्षामनोविज्ञानस्य प्रमुखम् उद्देश्यमिति मया उक्तम्। अर्थात् शिक्षायाः उद्देश्यप्राप्तौ सहायता प्रदानम्। शिक्षायाः उद्देश्यप्राप्तौ सहायता प्रदानम् एव शिक्षामनोविज्ञानस्य उद्देश्यम् इति मया उक्तमस्ति। अनन्तरं शिक्षायाः प्रमुखम् उद्देश्यं यदासीत् अन्तर्निहितशक्तीनां विकासः, सर्वाङ्गीनविकासः एवं तस्य समाजोपयोगी नागरिक इव निर्माणमिति यदुद्देश्यमस्ति तत्र भागद्वयं वर्तते। एकं भवति छात्रसम्बद्धम्, अपरम् अध्यापकशिक्षणसम्बद्धं। तर्हि मनोविज्ञानस्य शिक्षामनोविज्ञानस्य उद्देश्यानि छात्रसम्बद्धानि उद्देश्यानि इव एवम् अध्यापकसम्बद्धानि उद्देश्यानि इव मया अत्र प्रस्तुतं। सर्वैः अपि अवगतम् इति विचिन्त्य अहं समापयामि। धन्यवादाः। नमो नमः।